स्कन्धशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्वरे नित्यमायुष्कामा प्रसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं विटीयकं द्वितीयं कृष्णपिङ्गाक्षक्रं चतुर्थतं लम्बोदरं पञ्च पञ्च षष्ठं विकटमेव तं षष्ठमं विकटराजेन्द्रनूलवर्णं प्रकाशकं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशे तु गजानना द्वादशैतानि निसन्ध्याय पटेन्दरा न च विघ्नं तस्य सर्वसिद्धिं गणप्लभ विद्यार्थी लभते विद्या धनादि लभते गतिं पुत्रादि लभते पुत्रा मोक्षाति लभते गतिं जपेद गणपति स्तोत्रं सद्विर्मासे फलं प्लवे संवत्सरे सिद्धिं च लभते नाथ संस्था अष्टोग्योग ब्राह्मणे वेश लिपिट्वाय समर्पय तस्य विद्याभय सर्वा गणेशस्य प्रसादता इति श्री नारकप्राणिसङ्कटनाशनं श्री गणपति स्तोत्रं सम्पूर्णम्।